देवानां गमनार्थं सुरक्षताम् पूर्वे घण्टारवं तत्र देवताह्वानराञ्जनम् गिरिघण्टानादनं कृत्वा कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पदान् शृण्वन्नोतिभिः सीदसादनम् महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतो वाग्देव्यै नमः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांति। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि नश्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुम्हिता सन्धिः सैषा गणेश विद्या गणकर्षिः निश्रुतगायत्री छंदा श्री महागणपतिर्देवता। ओम
ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते विप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता। नमः शिवायेति बीजम् शिवतरायेति शक्तिः नमः सोमायेति कीलकम् साम्ब परमेश्वर प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः। दक्षपूर्णमासात्मने तर्जनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढपशुबन्धात्मने नामिकाभ्यां नमः। ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दशपूर्णमासात्मने शिरसे स्वाहा। चातुर्मासात्मने शिखाये वषट्। निरूढपशुबन्धात्मने कवचाय हुम्। ज्योतिष्ठोमात्मने नेत्रत्रयाय वषट्। सर्वकृत्वात्मने अस्त्राय फट्। भूर्भुवस्सुवरो दिग्बन्धः। ध्यानम् आपाताडनमस्तरान्तभुवन ब्रह्माण्डभाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाकृतमेकवीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रो विषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहापसितमर्कभासमाना भुजङ्गैः कंठे काला कबर्धा कलितशकला चन्द्रकोदण्डहस्ता दक्षारुद्राक्ष मूर्धा प्रणतमया शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्तं प्रकटितविभव प्रयच्छन्तु सौख्यम् शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे। ॐ शंच मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे शोश्च मे प्रसोश्च मे क्षीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे चयनञ्च मे शूषा च मे सुविरञ्च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवभूतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूव ते तनो शिवा शरव्या या तवतया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी दयानस्तनुवा शन्तमया गिरिशन्ताभिषाकशीः या विशुं गिरिशन्तहस्ते विभक्ष्यस्तवे शिवां गिरित्रतां कुरु मायुं श्रीपुरुषं जगत्
शिवेन वचसा त्वा गिरिशाक्षा वदामसि यदा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अद्य वोचदधिभक्ता प्रथमो दैव्योऽपिषक् हरीश्च सर्वान् जम्बयन् सर्वास्ययातु धान्यान् असौ यस्ताम्रो अर्णौतमभ्रः सुमङ्गलः ये चेवागुं रुद्राभितो दिक्षुषिता सहस्रशो वैशाखुं नेणयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपादशन्नदशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वान्नोऽहं तेभ्यो करन्नमः प्रमुञ्चतन्वनस्व उभयोराग्नियोर्जाम् याश्च ते हस्तैषवः पराता भगवो वप अवतद्यतनुस्त्वगुं सहस्राक्षरते जुले निशीर्य शल्यानामुखा शिवोरः सुमना भवान् विद्यन्तनुः कपर्दिनो विशल्यो बाणवागुम्मुता अनेचन्दस्य च वापुरस्य निषङ्गति याते हेतिर्मेणुष्टमहस्ते बभूवते तनु दयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नाथताय कृष्णवे उवाभ्यामुदते नमो बाहुभ्यां तव तन्मने हरिते तन्मनो हेतिरस्मान् ऋणक्तु विश्वतः अतो येषु विस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेत्राणां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चये घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनाभ्यादिनीनां पतये नमो नमः ककुबाहिर्षङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणैषुधिपते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुताविभ्यो जिगागुं सद्भ्यो मुष्टतां पतये नमो नमो धिमद्भ्यो रक्तञ्चरद्भ्यग्रग्रन्थानां पतये नमो नमः उष्णीशिरे गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिरथानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशुद्धभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रतभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः समाभ्यः समापदिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपदिभ्यश्च वो नमः नमः आभ्यादिभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यश्च गुम्मतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्यः
शुल्लकेभ्यश्च वो नमो रतिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो धन्वकृभ्यश्च वो नमो बृहयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो भीरुष्टमाय चेजुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च धिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जगन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः मुर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरताय च नमः शूराय च विन्दते च नमो वर्मिणे च वरुदिने च नमो बिल्विने च कवचिने च नमः श्रुताय च सुरसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च युधिमते च नमः तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वक्ष्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वराय च दूरे वराय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः धाराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शीर्ष्याय च मूल्याय च नमः भाग्याय च भाग्याय च नमः प्रकरणाय चोत्तरणाय च नमः आधार्याय च लास्याय च नमः शक्याय च पेन्याय च नमः श्रीकृत्याय च प्रभाष्याय च नमः हिरण्याय च प्रवद्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्टाय च नमो हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्याय च हृदयाय च नमो लोप्याय च लप्याय च नमः ऊर्ण्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय च विघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विषिन्मत्येभ्यो नमः निरतेभ्यो नमः वीमत्येभ्यः रामे अन्तरस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां आवेर्मा रोगो येषां किञ्चनामवत् याते रुद्रशिवा तनो शिवा विश्वाः वेशति शिवा रुद्रस्य वेशति तया नो मृजीवसे इमागुं रुद्राय तपसे कपर्दिने वीराय प्रवरामहे मतिम्
यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्चञ्चयो चमनुरायणे पिता ददर्शाम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानो क्षन्तमुतमानो उक्षितम् मानो वदेत्पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मानायुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रवामितो वतिर्विष्मन्तो नमसा विधेमते आरात्ते गोग्नभूतपूरुषग्ने क्षयद्वीराय सुनमस्मेते अस्तु रक्षा च नो हरिजदेव ब्रूयदा च नः शर्म यच्छद्विवर्हाः सुतं गर्तसदयुवानं मृगन्न भीममुपाद्मुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परिद्वेषस्य दुर्मतिरगायो नमस्तिराम भगवद्भ्यस्तनुष्वमीडस्तोकायतनयाय मृडय मीडुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसानाचरपिनाकं त्रिप्रदागये विनिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतयोन्यमस्मन्निव बन्धुता सहस्राणि सहस्रधा बाहुवोस्तव हेतया तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् येषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन्मात्यर्णवेऽन्तरिक्षे भवादि नीलग्रीवा शिलिकण्ठा सर्वालक्षमाचराः नीलग्रीवा शिलिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासर्कबन्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु विभतो जनान् ये पताम्बतिरक्षे अनिलमृदायव्युधः ये दीर्घानि प्रचरन्ति सुखावन्तो निषङ्गिनः य एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे एषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोदीचे दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु देयं जिष्मो यश्च नो द्वेषितं भोजम्भे ददामि ब्रह्मकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुयोषधीषु यो रुद्रो विश्वा भुवना विवेद तस्मै रुद्राय नमो अस्तु तमुष्टु येषुस्तन्वायो विश्वस्य क्षयदिवेशजस्य यक्ष्वामहेशो मनसाय रुद्रं नमो देवमसुरं दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तर अयं मे विश्ववेदयोऽयं शिवाभिवर्षण एते सहस्रमयुतं पाशा मृत्योपत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्ति शान्ति शान्तिः ॐ अग्ना विष्णु सजोषसेमा वर्धन्तु वां गिरः जुम्नैर्वादेभिरागतम् वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीदिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्राव
नामश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे तनुश्च मे कर्म च मे वर्म च मे अंगानि च मे स्थानि च मे परोगं च मे शरीराणि च मे जैष्ठं च महाधिपत्यं च मे मन्युश्च मे वामश्च मे वश्च मे वच्च मे जेवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे दृशिश्च मे क्रीडा च मे मोदश्च मे गातं च मे जनिष्यमानं च मे शोकं च मे सुहृदं च मे विद्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुखं च मे सुपदं च मरुद्धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शंच मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे दृशिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञातं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मरुदं च मे मृतं च मे यक्ष्मं च मे रामयश्च मे जीवातुश्च मे दीर्घायुक्तं च मे रमित्रं च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ऊर्ज मे सुमृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रं च मौभिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे रञ्च मे सुश्च मे प्रियश्च मे हवाश्च मे माशाश्च मे तिलाश्च मे मुद्राश्च मे कलुवाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे रवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्वाच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यश्च मे यश्च मे शीशञ्च मे तपुश्च मे श्यामं च मे लोहं च मे घ्निश्च महापश्च मे वीरुधश्च महोषधयश्च मे कृष्णपत्यं च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां विद्धं च मे विद्धिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे तच्च महेमश्च महिदिश्च मे गतिश्च मे अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे त्वष्टा च महीन्द्रश्च मे दाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे श्विनौ च महीन्द्रश्च मे मरुदश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे तरिक्षं च महीन्द्रश्च मे द्यौश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे भूता च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अगुंशश्च मे रश्मिश्च मे दाद्यश्च मे दिपदिश्च उपागुंशश्च मे इन्द्रयामश्च महीन्द्रवायुश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च महाग्रणयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदुग्रहाश्च मे जिघ्राह्याश्च महीन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे महेन्द्रश्च महानीचश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थीवतश्च मे आर्योजनश्च मे
इद्वच्च मे बर्हिश्च मे वेदिश्च मे दृष्टियाश्च मे सुधश्च मे समसाश्च मे गावाणश्च मे सर्वश्च मौप्रवाच्च मे दिशवणे च मे द्रोणकलशश्च मे वायव्यादि च मे भूतभृच्च माधवनीयश्च महाग्नेत्रञ्च मे अविद्धानञ्च मे सुहाश्च मे सदश्च मे पूर्णाशाश्च मे वज्राश्च मे वृतश्च मे स्वराकारश्च मे अग्निश्च मे कर्मश्च मे त्रश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयो दृष्ट्या बृहदन्तरे च मे यज्ञेन कल्पेताम् गर्भाच्च मे वत्साच्च मे त्रविच्च मे त्रवीच्च मे दिद्यवाच्च मे दिद्यौही च मे पञ्चावी च मे पञ्चावी च मे त्रिवत्सच्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च मरुषवश्च मे वेगच्च मे लड्वाच्च मे धेनुश्च महायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादश मे द्विसहस्र मे पंचदश मे सप्तदश मे नवदश एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुष्षष्ठ मे चौदश मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धाश्च व्यष्टिश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च बृहस्पतिरुक्तामदानिशकं शिषद्विश्वे देवासु तवाच पृथिवीमा कर्मामायुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोनुमदन्तु ओम शांति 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 ओम तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ओम शांति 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् तमोमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं जिवि त्रिपादोर्ध्वमुदैः पुरुषः पादोऽस्येहापवात् पुरः ततो विश्वं व्यक्रामत् शासनानजने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यधिष्ठत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा एवा यज्ञमतन्वत पतन्तो अस्यासि राज्यम्
ग्रीष्म युष्मशरद्धवी सप्तास्यासन् परिदयः सप्त समिनः कृताः देवायज्ञं तन्वानाः अवद्नं पुरुषं पशुं तैयज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयस्ते तस्मात् यज्ञाः सर्वभूतः संहृतं वृषदाज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्रये तस्मात् यज्ञाः सर्वभूतः वृषसामानि जज्ञिरे चन्द्रागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयानतः गावो जज्ञिरे तस्मात् जाता जावयः यत्पुरुषं व्यदतुः कथितां व्यकल्पयन् मुखं किमस्य कौ बाहु कावो रूपानामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूर्वो तदस्य यद्वैश्यः तद्व्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखा इन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् ईष्णौ समवर्तत अद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकानुमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदासे दाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रजिशतस्रा तमेवं विद्वानमुदयमवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनागं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताति तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमुदयमवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसा यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असंवचे ईक्षते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना तच्चैयो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः अथ पुरुषो वै नारायणो कामयतः प्रजा सृजेति नारायण
नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च तं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रः वसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अतनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः ईशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणेवेदकं सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद सविष्णुरेव भवति सविष्णुरेव भवति ॐ इत्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपदिष्टात् ॐ इत्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो वै नारायणस्याष्टाक्षरं पदमध्येति अनबभ्रवः सर्वमायुरेति विन्दते प्राजापत्यगुम्राय स्फोटं गोपत्यं ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति ताने यदा समवर्तते ततोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदितावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्तमेकं नारायणं कारणरूपमकार परब्रह्मो एतदथर्वशिरो योधीते प्रातरदीयानो रात्रिकृतं पापं नाशयति सायमदीयानो दिवसकृतं पापं नाशयति आद्यन्दिनमादित्या विमुखो दीयानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षं देवं विश्वाक्षरं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणकुम्भरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्म तत्त्वं नारायणः परः
नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो निष्ट्यापितस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकुं शिलाभिस्तुलं पद्याकोशसन्निभम् तस्यान्ते सुशिरकुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः सोऽग्रपुर्विभजन्तिष्ठन्नाहारमजरः कविः हिरण्यकोद्गमलशायी रश्मयस्तस्य सन्ततः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्नियोद्भागवस्थितः नीलतो यतमध्यस्था विद्युल्लेखे भास्वरः नीवारशोकवत्तन्वि पीताभास्वत्यरूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मः सजीवः सारिसेन्द्रसोऽक्षरः परमस्वराट् हृदयं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्मुखं वीर्याणि प्रवोचं पार्थिवानि विवमेरजागुंसियोऽस्कवायुरुत्तरगुं सदस्तं विचक्रमाणस्त्रेदोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्नप्त्रेस्तो विष्णो शूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियविपातो अस्याम् नरो यत्र देवयो मदन्ति गुरुक्रमस्य सैबन्धुरित्वा विष्णोः पदे परमे मध्वोत्साह प्रदद्विष्णुस्तवते वीर्याय भृगो न भीमः कुचरो गिरिष्टाः यस्योरुषु द्विषु विक्रमणेषु अरीक्षयन्ति भुवनानि विश्वाः परो मात्रया तनुवाकृताना नरे महित्वमन्वश्नुवन्ति उभेते विद्मरजसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से क्षेत्राय विष्णुर्मनुषेण शस्यन् ध्रुवासो अस्य कीलयोजनासः ओरुक्षितिं सुजनिमाचकार देवः पृथिवीमेष एताम् विचक्रमे च तस्य सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् वेषगृह्यस्य स्तविरस्य नाम अतो देवा अवन्तु यूयतो विष्णुः विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे फलम् समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णो भोगा अदाभ्यः ततो धर्माणि धारयन् विष्णो धर्माणि पश्यत यतो प्रदानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदगुं सदा पश्यन्ति सूर्यः दिवीव चक्षुराततम् विष्णोर्यत्परमं पदम् पर्याप्यानन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति ॐ शान्ति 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 ॐ हिरण्यवर्णां वर्णीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो तां महावः जातवेदो लक्ष्मीमनपगामिनीं
यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां वस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तत्फयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अस्मिन् नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भाग्या अलक्ष्मी उपैतृमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुभ्रवासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अवोधिमसमृद्धिं च सर्वां निर्नुत मे गृहात् गन्धद्वारां दुरादक्षां नित्यपुष्टान् करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमयि पशूनां रूपमन्नस्य महिषी श्रयतां यशः कर्दमेन प्रजा भूता मयि संभव कर्दमा श्रियं वाचय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिग्धानि चिक्लीतमस मे गृहे निज देवीं मातरं श्रियं वाचय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यज्ञकरिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वा विन्देयं पुरुषानहम् महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्समायुष्यमारोग्यमावीताच्छोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्ति शान्ति शान्तिः ॐ जातवेदसे सुनवामसोममनाति यतो निरादिवेदः सनः पर्षदति दुर्गाणि विश्वा नावेम सिन्धुन्दुरिताद्यग्निः तामग्निवर्णां तमसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयातव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूज्य पृथ्वी बहुलान उर्वी भवातोकाय तनयाय शय्यो विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावदुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृथराजितकं सामानमुग्रमग्नियं भुवेम परमात् सदस्तात् सनः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरिताद्यग्निः रत्नोषि कवीभ्यो अध्वरेषु सनात्सहोतानव्यस्य सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्दुष्कमहिजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ यश्चन्द्र
छन्दसां वृषभो विश्वरूप छन्दोभ्योऽध्यवृता सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवदारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविष्णुवम् ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाय ॐ शान्तिः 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 मेधा देवी जुषमाणा नागात् विश्वाची भद्रा सुमनस्य माना त्वया जुष्टानुदमाना दुरुक्तात् बृहद्वदेव विदते सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेदे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना भुवावा दत्ता पुष्करस्रजा अप्सरासु चया मेधा गन्धर्वेषु च यन्मनः दैवी मेधा सरस्वती सामा मेधा सुरभिर्जुषतागु स्वाहा आमा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ओजस्वती पयसा पिन्वमाना सामा मेधा सुप्रतीका जुषन्ताम् मयि मेधां मयि प्रजा मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो प्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ प्रातरग्निं प्रातरिन्द्रगुं ववामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं भुवेम प्रातर्जितं भगमुग्रगुं भुवेम वयं पुत्रमदितेयो विधत्ताम् आर्द्रश्चिद्यं मन्यमानस्तुरश्चिद्राजा चिद्यं भगं भक्षीत्याह भगः प्रणेत भगसत्यराजो भगेनां देवुदपदन्ना भगः प्रणोचने गोभिरश्वैर्भगः प्रणुवन्तः स्याम उतेदानीं भगवन्तः स्यामो प्रपित्व उत मध्ये अह्नाम् उतोदितामगमन् सूर्यस्य वयं देवानागं सुमतौ स्याम भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तः स्याम तन्त्वा भगः सर्व इज्जो अवीमी सनो भगपुर एता भवेह समध्वरा योषसो रमन्तदधिक्रामे वयुजये पदाय अर्वाचीनं वसुविनं भगन्नो रथमिवाश्वावाजिन आवहन्तो अश्वावतीर्गोमतीर्न उषासो वीरवतिः सरमुच्चन्तु भद्राः युतन्तु आना विश्वतः प्रपील यूयं पात स्वस्तिभिः सदा नः यो माग्ने भागिनगुं सन्तमता भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु भाग्यदेवतायै नमः ॐ शान्ति शान्ति शान्तिः ॐ निरनपतये नमः निरनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय
नमः दिव्यलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः ज्वलाय नमः ज्वललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः रुद्रकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ शान्ति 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 ॐ पुरुषस्य विद्मता साक्षात् महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनकाय विद्महे तीक्ष्णदग्गस्त्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे भास्कराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे राजीराय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ब्रह्मपत्नी च विद्महे महाविद्याय धीमहि तन्नो सरस्वती प्रचोदयात् काकध्वजाय विद्महे खड्गहस्ताय धीमहि तन्नो मन्दः प्रचोदयात् दक्षिणामूर्ते च विद्महे ज्ञानसदाय धीमहि तन्नो दिशा प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् ॐ शान्ति शान्ति शान्ति।
ओम अग्निहोत्रात्मने हृदयाय नमः दक्षपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखाये वषट् निरूढपशुबन्धात्मने कवचाय ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् सर्वकृत्वात्मने अस्त्राय फट् भूर्भुवस्सुवरोमनिर्विमोका ओम शांति शांति शांति। ओम रुद्राभिषेकानन्तरं यवं वस्त्राणि देवसावसाते नमो वचित्रमन्तवो सर्गाः अवातिरतमृतानि विश्वार्वतेन विद्रावणातयेते वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सहजं पुरस्तात् आयुष्मध्यं मृतं शुक्लं यज्ञोपवीतं परमस्तु तेजः उपवीतं धारयामि आभरणार्थे अक्षतां समर्पयामि गन्धद्वारां दुरादर्शाङ्गरीषिणी ईश्वरीं सर्वभूतानां तामिहोपक्वयेष्यं दिव्यपरिमलगन्धान् धारयामि आयनेत्रे परायणे दूर्वारोहन्तपुष्पिणे हृदाश्च पुण्डरीकाणि समुद्रस्य ग्रहाय मे अलङ्कारार्थाय अक्षतां समर्पयामि माल्यानि च सुगन्धीनि माणिक्यादीनि च पुष्पो मया कृतानि पूजानि पुष्पोऽयं प्रतिगृह्यतां पुष्पमालिकां समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमचूर्णं समर्पयामि सिन्दूरचूर्णं समर्पयामि नानाविधमङ्गलद्रव्याणि समर्पयामि नमस्करोमि अताङ्गपूजां करिष्ये ओम सुंदराय नमः ओम एकदत्ताय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम कुमारगुरुवे नमः ओम मूषिकवाहनाय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम प्रदोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरे नमः ओम श्री कृष्णाय नमः आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः नानाविधमङ्गलद्रव्याणि परिमलपत्रपुष्पाणि समर्पयामि नमस्करोमि ओम दशांकुं नुपुरं रूपं सुपद्यं च मनोहरं सकलानुतयितं दोयं प्रतिष्ठिता वनस्पतिरसोत्पन्नो वृन्दाद्यो गन्धोपमः आर्तेय सर्वदेवानां रूपोऽयं प्रतिष्ठिता रूपमाग्रावयामि ओम आचरं सर्वसिद्धयुक्तं वलिना गोत्रमया प्राणमङ्गलदेवं त्रैलोक्यं विलापः भक्त्यादीपं प्रयच्छामि देवाय परमात्मने दीपदर्शयामि धूपदीपानन्तरमाचमनीयं समर्पयामि आचमनीयानन्तरं परिमलपत्रपुष्पाणि समर्पयामि दूर्णे भाजनाग्रे मणिकनकचिते गोकृताक्तान् सुपक्वान् भक्ष्यां भोज्यं च लेह्यम् अपरिमितमहाशोषमन्नं निधाय नानाशाकैर्पेतं दधीमदोसुकृतक्षीरपानीयुक्तं ताम्बूलं चापविष्णो प्रतिदिवसमहं मानसे कल्पयामि विश्वामित्रस्य ओम भूर्भुवः सत्यं दुरितेन परिचिन्तयामि कामधेन स्वरामि तेन मुद्रा अमृतमस्तमृतमवर्धनमसि स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा ध्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा आवाहिते सर्वेभ्यो देवेभ्यो नमः नारिकेलफलं निवेदयामि अपात्रफलं निवेदयामि नारंगफलं निवेदयामि कदलीफलं निवेदयामि काश्मीरसेव्यफलं निवेदयामि बहुकुसुमफलं समेवे मध्यमफलं निवेदयामि नारंगीफलं निवेदयामि मध्ये मध्ये स्वागोत्सवं समर्पयामि रक्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि करोत्रं समर्पयामि उदराचमनं समर्पयामि ओम
हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणां समर्पयामि हिरण्यवासो पूर्णं ददाति मधुव्योतानेति विकटात्मकमणि एकदैवन्वानाय तेजोदानि साम्राज्यं भोगं भारवेश्वं महाराजनाधिपत्यम् अयं समस्तपर्यन्ता सार्वभौमा भारवाहिनां दातापराधो पृथ्वी समस्तपर्यन्ता एकवाहिनी कर्पूरवृन्दनीराजनं वर्धयामि कल्याणात्मकगात्राय महाविदार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् मङ्गलभगवान् विष्णो मङ्गलं गणपतिश्च मङ्गलं पुण्डरीकाच मङ्गलाय तनोहरि शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः विराजनं दर्शयामि विराजनानन्तरमाचमन्यं समर्पयामि समर्पयामि रक्षान्धारयामि आत्मरक्षान्धारयामि यो वां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपमायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मनुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमनुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम्
आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसय्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदान्तो सर्वप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परः स महेश्वरः आवाहनेभ्यो सर्वेभ्यो देवेभ्यो नमः वेदोक्तमन्त्रपुष्पं समर्पयामि लक्ष्मीनमस्कारामि समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि विनश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवान् ताहि मां कृपया देव शरणागतवत्सल तस्मात् कारुण्यभावेन रक्ष रक्ष जगदीश्वर रक्ष रक्ष पुरुषोत्तम ओम स्वस्ति प्रजाभ्यां परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्कृतं तु मया देव परिपूर्णं तदस्तु मे प्रायश्चित्तानि शेषानि सर्वकर्माणि चानि वै यानि शेषामशेषेण श्रीकृष्णानुस्मरणं मम यदक्षरं पदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम हरि ओम हरि ओम हरि ओम श्री गुरुभ्यो नमः हरि ओम।